महागणाधिपत्य नमः महा, श्री कार्तीक का दामोदर आशीर्वादफलसिद्धिरस्तु श्री दामो सिंधु सिन्धुदेशोद्भवो विप्रो नाम्न्या सत्यव्रतः सुधी विरक्त इन्द्रियार्थेभ्यस्तत्वा पुत्रगृहादिकम् वृन्दावने स्थितः कृष्णमारराधादिवानिशम् निःस्वः सत्यव्रतो विप्रो निर्जने व्यग्रमानसः कार्तीके पूजयामासा प्रीत्या दामोदरं नृप तृतीयेह्नि सकृद्भुङ्क्ते पत्रं मूलं फलं तथा एवं भावसमायुक्तो भक्त्या तद्गतमानसः पूजयित्वां हरिं स्तौति प्रीत्या दामोदराभिदम् सत्यव्रत उवाच नमामीश्वरम् सच्चिदानन्दरूपम् लसत्कुण्डलम् गोकुले भ्राजमानम् यशोदाभियो लूखले धावमानम् ततो दूतगोप्या रुदन्तम् मुहुनेत्रयुग्मम् रुजन्तम् कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुः श्वासकम् पत्रिरेखाङ्ककण्ठं स्थितम् नौमि दामोदरं भक्तवन्द्यम् वरं देवदेहीश मोक्षावधिं वा न चान्यम् वरेषादपिह वरेशादपीह इदन्ते वपुर्नात गोपालबालम् सदा मे मनस्याविरास्ताम् किमन्ये इदम् ते मुखाम्बोजमत्यन्तनीलैर्वृतम् कुन्तलैस्निग्धवक्त्रैश्च गोप्य मुहुश्चुम्बितम् बिम्बरक्ताधरम् मे मनस्याविरास्थामलम् लक्षलाभ्यै नमो देवदामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नम् कृपादृष्टिवृष्ट्यातिदीनम् च रक्ष गृहाणेश श मामग्नमेवाक्षि दृश्यम् कुबेरात्मजौ वृक्षमूर्ति च युद्धत्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकामे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्ते सुधाम्ने स्फुरद्धिपधाम्ने तथोरहस्थविश्वस्य धाम्ने नमस्ते नमो राधिकायै नमो नमोऽनन्तलीलाय देवाय तुभ्यम् नारद उवाच सत्यव्रतद्विजस्तोत्रं श्रुत्वा दामोदरो हरिः विद्युल्लीलाचमत्कारो हृदये शनकैरभूत् इति श्रीमहापुराणे सत्यव्रतकृतश्रीदामोदरस्तोत्रम्